सविता पश्चातात् सविता पुरस्तात् सवितोत्तरात् सविता धरात् सविता नः सुमधु सर्वदा सविता नो रासताम् दीर्घमायुः सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रपद्यवता देशः अरुणाः काण्डऋषयः अरण्यैत्यात्मानो अध्रुवः देवीर्भुवनसुवरीः पुत्रत्वायमेषुत आनामे महाभागाः महसो महसस्वः देवी पर्जन्यसु नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्।